अस्मासु विराजन्ते श्रीजगन्नाथ संस्कृत विश्वविद्यालयस्य कुलपतिचराः वैयाकरण वृद्धन्याः आचार्याः किशोरचंद्र पाढ़ी महोदयाः मुख्यातिथित्वेन अत्र विराजन्ते। तेषां सम्माननं कर्तुं अस्माकं परिसरस्य निदेशकः आचार्याः प्रोफेसर बनवाटी विश्वाल महोदयाः संप्रार्थ्यन्ते। रांकप्रदानेन पुष्पगुच्छप्रदानेन फलप्रदानेन च तेषां महानुभावानां सम्माननं कुर्वन्तु। अतिथि देवो भव इति अस्माकं परंपरा वर्तते, तामेव परंपराम् अनुसृत्य सर्वत्र अतिथीनां सर्वेषां तत्र स्वागतम् अस्माभिः क्रियते। अतिथीनां यत्र स्वागतं न भवति तस्य तत्र पापं भवति इति अस्माकं परंपरायां भवति अस्ति। अतएव भवन्तः सर्वेपि करताडनध्वनिना तेषां सुयोग्यानां दायादानां प्रोफेसर पाढ़ी महोदयानां स्वागतं कुर्वन्तु। तदनु अस्य परिसरस्य निदेशकः आचार्यः प्रोफेसर बनवाले विश्वाल महोदयः आसु कवयः भवन्ति, एवे आचार्यः विद्वांसः भवन्ति, तेषां अपि स्वागतीकर्तुम् अत्र परिसरस्य वरिष्ठाः आचार्यः आचार्य ललित कुमार साहू महोदयः अनुरुध्यन्ते। फलप्रदानेन पुष्पप्रदानेन च तेषां महानुभावानां स्वागतं भवति। भवन्तः सर्वे करताडनेन अपि तेषां स्वागतं कुर्वन्तु। अस्य कार्यक्रमस्य सभापतयः अध्यक्षाः अस्मत् परिसरस्य निदेशकाः कवयः आसुकवयः सरलहृदयाः सुशासकाः आचार्याः प्रोफेसर बनमाली विश्वाल महोदयः समनुरुध्यन्ते। आद्यक्ष भाषणेन सभाविमान सभायन्तु अस्मान् अनुगृह्णन्तु आचार्याः विश्वाल महोदयः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। वंदे सुरभाषां रम्यां हृद्यां सुललितां गिरं वंदे विश्वमनोज्ञां तां वंदे संस्कृतमातरम्। अद्य संस्कृत सप्ताह महोत्सवस्य उद्घाटन महोत्सव उद्घाटन सत्रे अधिमंचम विराजमानः अद्यतनीय कार्यक्रमस्य मुख्यातिथयः महन्तः वैयाकरणाः अन्येषु बहुषु शास्त्रेषु कृतभूरि परिश्रमाः जगन्नाथ संस्कृत विश्वविद्यालयस्य पूर्वकुलपतयः आचार्यः किशोरचंद्र पाढ़ी महोदयः धर्मशास्त्र विभागस्य विद्याशाखायाः इति वक्तव्यं धर्मशास्त्र विद्याशाखायाः अध्यक्षः आचार्यः ललित कुमार साहू महोदयः पुराणेति सह इतिहास विद्याशाखायाः अध्यक्षः आचार्यः मिनति रथ महोदयः दर्शन शाखायाः दर्शन विद्याशाखायाः अध्यक्षः आचार्यः गौरीप्रिया दास महोदयः जाः अस्य संस्कृत सप्ताह महोत्सवस्य समन्वयकः भवन्ति, तथा च संचालकः डॉक्टर नंदीघोष महापात्र महोदयः। उपमंचं विराजमानः समेपि परिसरस्य मान्याः आचार्याः छात्रबंधव अद्य प्रातरारभ्य अस्माकं संस्कृत सप्ताह महोत्सवस्य आरंभः जातः, तस्य औपचारिकम् उद्घाटनम् इदानीं क्रियते। प्रातः कालादारभ्य अद्यावधि नाना प्रतियोगिताः विद्यालयस्तरीयाः प्रतियोगिताः अपि आयोजिताः आसन्। आगामिनि सप्ताहे द्वादशदिनानि यावत् द्वादशदिनानि एतदर्थं यतोहि मध्ये अवकाशाः सन्ति, अवकाशान् विहाय यदि योजयामः तर्हि सप्ताहः एव भवति। अष्टाविंशदिनाङ्के
अस्य महोत्सवस्य सम्पूर्णसत्रं विधास्यते। तावत् सर्वत्र परिसरेषु संस्कृतमयं वातावरणं भविष्यति। वस्तुतः अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयः वर्तते, सर्वेषु परिसरेषु सर्वदा एव संस्कृतमयं वातावरणं भवेत्, न केवलं संस्कृतसप्ताह अवसरे। तथापि वयं मध्ये मध्ये राष्ट्रभाषायाः उत्कलभाषायाः प्रायः प्रयोगं कुर्मः, किन्तु अद्य सङ्कल्पं ग्रहीष्यामः यत् संस्कृतसप्ताह अवसरे सर्वे वयं संस्कृतेन व्यवहारं करिष्यामः। कक्षासु तु कुर्मः एव, परन्तु बहिरपि यत्र कुत्रापि भाषणं कुर्मः तर्हि संस्कृतेन भाषणं कुर्मः इति एकः सङ्कल्पः क्रियते चेत् संस्कृतसप्ताहस्य किञ्चित् वैशिष्ट्यं भविष्यति, वैशिष्ट्यं भवेदेव। संस्कृतसप्ताहस्य पालनं किमर्थं क्रियते इति मत्पूर्ववक्तृभिः प्रायः उक्तं, कदा आरभ्य क्रियते, किमर्थं क्रियते, एतत् सर्वं एतैः एताभिश्च प्रतिपादितं। मुख्य अतिथिभिः प्रायः संस्कृते कीदृशं विज्ञानं वर्तते, शास्त्रं वर्तते, कीदृशी परम्परा वर्तते, एतत् सर्वं स्वल्पेनैव समयेन सर्वम् आहत्य सर्वं संहृत्य ते उक्तवन्तः। बहु वक्तव्यं नावशिष्यति। तथापि संस्कृतस्य सप्ताहः इदानीं वर्तते, संस्कृतस्य गौरवगानं यावत् क्रियते तावत् न्यूनमेव भवति। सर्वैः क्रियते चेत् आवृत्तिः भवति चेत् भवतु नाम, संस्कृतस्य गौरवगानं कर्तव्यमेव, सर्वेषां मुखात् भवेत् संस्कृतस्य गौरवगानं। संस्कृतं नाम दैविवा अन्वाख्याता महर्षिः, संस्कृतं दैविवा सुरभाषा अमरभाषा इति वयं जानीमः, परम्परा विश्वसिति। तत्संस्कृतम् अमरभाषा किमर्थं, दैवीभाषा किमर्थं? न संस्कृतेन यत् किमपि उच्यते, यत् किमपि लिख्यते, तद् अमरं भवति। संस्कृते एतादृशी क्षमता वर्तते, यत् किञ्चित् संस्कृतेन क्रियते तद् अमरं भवति। तदर्थमेव अद्य वैदिककालादारभ्य एतावत् कालं यावत् यानि शास्त्राणि लिखितानि, साहित्यानि लिखितानि, तत्सर्वम् अमरं कालजयि। काव्यं, शास्त्रं, दर्शनं, यत् किमपि शास्त्रं भवति, तत् कालजयिनं कर्तुं शक्तिः संस्कृते वर्तते। अतः इदानीमपि शास्त्रं लिख्यते। मया गतसप्ताहे तत्र पतञ्जलि योगपुठे तत्र मया गतम् आसीत्, तत्र एकः प्रसङ्गः आसीत्, तत्र सौमित्रनिदानम् इति एकः ग्रन्थः विरचितः। सौमित्रनिदानम् इति निदानशास्त्रं वर्तते। अस्माकं परम्परायाम् आयुर्वेदे निदानशास्त्राणि बहूनि आसन्, माधवनिदानम् इत्यादीनि बहूनि आसन्, परन्तु मध्ये निदानशास्त्रं न लिख्यते स्म। अनुसन्धानं तु भवत्येव, आयुर्वेदे अनुसन्धानं भवति, बहु शोधः जातः, बहुभिः विद्वद्भिः बहु किमपि लिखितमपि, किन्तु एतत् शास्त्रं किमर्थं न? एतद् अनुभूतम् अस्माकम् आचार्यैः यत् संस्कृतेन लिख्यते तत् कालजयी भवति। मया एकवारं प्रोफेसर् गोविन्दचन्द्रपाण्डेमहोदयः महान्तः विद्वांसः भवन्ति इतिहासे, संस्कृते, दर्शने, वैदिकसंस्कृतिः इति एकः ग्रन्थः तेषां प्रसिद्ध्यति। तत्र वैदिकग्रन्थानां, वैदिकमन्त्राणां ते काव्यरूपेण वैदिकमन्त्राः प्रस्तुताः सन्ति, वैदिकसंस्कृतिः इति हिन्दीकाव्यरूपेण वैदिकमन्त्राणां सारः तत्र लिखितः वर्तते। ते तैः भक्तिदर्शनविमर्शः, सौन्दर्यदर्शनविमर्शः इति एतादृशाः ग्रन्थाः तैः
लिखिता। मया एकवारं पृष्टं भवद्भिः शोधः आङ्ग्लभाषया क्रियते, हिन्दीभाषया क्रियते, सर्वं हिन्द्याम् आङ्ग्लभाषायां च लिखितमस्ति, तर्हि एषः प्रयासः किमर्थं भवता क्रियते? तैरुक्तं यावत् संस्कृतेन न लिख्यते तावत् तावत् तद् अमरं भवति, कालांतरे तस्य लोपः भवत्येव। अन्यासु भाषासु यद् लिख्यते तस्य जीवनं तावत् दीर्घकालिकं न भवति यावत् संस्कृतस्य भवति। तर्हि संस्कृतेन लिखामि, सौन्दर्यदर्शनं यदि संस्कृतेन लिखितं तत् स्थास्यति। वैदिककालात् अद्य यावत् यानि शास्त्राणि लिखितानि तानि तथैव सन्ति, सुभाषितानि लिखितानि तथैव सन्ति, तथैव वयं पालयामः। तर्हि एतदर्थं संस्कृतं दैवीभाषा, अमरभाषा, किन्तु सा आधुनिकी भाषा अपि भवति। इदानीम् उद्घोषणं वर्तते, संस्कृतं पठ आधुनिको भव। संस्कृतं पठित्वा इदानीम् आधुनिकाः भवितुम् अर्हन्ति भवन्तः। एषः युगः तादृशः इदानीम् आगतः। संस्कृतप्रसङ्गे यथा उषसुप्ते उषसः प्रसङ्गे उक्तमस्ति, सा पुरन्ध्री युवती इति। संस्कृतप्रसङ्गेपि विद्वांसः तथा वदन्ति, संस्कृतभाषा पुरन्ध्री युवती, प्राचीनात् प्राचीना, आधुनिकात् आधुनिकी सा भाषा वर्तते। यस्यां भाषायां यथा अस्माकं परम्परा विश्वसिति, अस्यां भाषायां ज्ञानं, विज्ञानं, संज्ञानं सर्वं तत्र वर्तते, यथा पाणिमहोदयः इदानीम् उक्तं। तत् ज्ञानं त्रिविधं भवति, ज्ञानं, विज्ञानं, संज्ञानं। तो ज्ञानम् इत्युक्ते न्याय, वैशेषिकं, साङ्ख्ययोगः, मीमांसा इत्यादि दर्शनशास्त्राणि, अन्यानि च शास्त्राणि, तत् ज्ञानरूपाणि। एवं च विज्ञानम् इत्युक्ते ज्योतिषं, वास्तुशास्त्रम्, आयुर्वेदः, योगः, एतत् सर्वं विज्ञानम्। अन्यच्च संज्ञानम् इत्युक्ते धर्मः, व्यवहारः, संस्कृतिः, एतत् सर्वं संज्ञाने अन्तर्भवति। तु संस्कृतम् एकम् एतादृशं किं वदिष्यामि, संस्कृतं केवलं भाषा नास्ति, संस्कृतं भाषा नास्ति, संस्कृतं भाषा वर्तते, साहित्यं वर्तते, शास्त्रं वर्तते, विज्ञानं वर्तते, सर्वं वर्तते अस्ति। संस्कृतसाहित्यं वैदिककालात् आरभ्य इदानीं कालं यावत् आधुनिककाले यत् साहित्यं लिख्यते इदानीं सर्वासु विधासु साहित्यं लिख्यते आधुनिककाले, महद् आश्चर्यं। विश्वस्य साहित्ये याः साहित्यिक्यः विधाः विधाः भवन्ति, सर्वाः विधाः प्रायः संस्कृते इदानीं सन्ति। तर्हि काव्यं पश्यामश्चेत् तत्र महाकाव्यमपि लिख्यते अद्य, तत्र लघुकाव्यानां बहवः भेदाः इदानीम् आगताः। तत्र लहरीकाव्यं, स्तोत्रकाव्यं, गलज्जलिका, एतत् सर्वं यत् लोकभाषाश्रितं यत् साहित्यं, हैकु, ताङ्का, वैदेशिकछन्दा छन्द छन्दाश्रितं छन्दसाश्रितं देशी लोकभाषा छन्दा छन्दसाश्रितं साहित्यम् इदानीं लिख्यते। नाटकेषु बह्व्यः नवीनः विधाः इदानीम् आगताः, यथा वीथिनाटकम् इदानीं लिख्यते, नभोनाटकं लिख्यते, रेडियो रेडियो रूपकं, पूर्वं तु तत्र रूपकाणां दशभेदाः आसन्, उपरूपकाणि अपि बहूनि आसन्, तानि विहाय इदानीं नवः विधाः संस्कृतनाटकेषु अपि भवन्ति। नुक्कड्नाटक, नुक्कड्नाटक इत्यादि इदानीम् अस्माकं छात्रैः विभिन्नप्रसङ्गेषु नुक्कड्नाटकं, वीथिनाटकम् इदानीं मञ्चस्थं क्रियते मार्गे। एवमेव कथासु नैकाः नवीनाः विधाः इदानीम् आगताः। तत्र कथाः तु आसन्नेव, कथा आख्यायिका, तत् उपन्यासरूपा, पूर्वं गद्यविधासु आसन्, परन्तु इदानीं लघुकथा तु आसीदेव। एकविंशशताब्दे, ऊनविंशशताब्दे, एकविंशशताब्दे लघुकथायाः साम्राज्यं
वर्तते किन्तु यदि एकविंश शताब्दे वयं पश्यामः तर्हि इदानीं टुटकथा इति लघुकथायाः अपि लघुरूपम् आगतम् अणुकल्पम् अणुकल्प इति यत् उत्कलभाषायाम् उच्यते पुटकथा संस्कृते पुटकथा शब्दः अपि प्रयुज्यते टुटकथा पुटकथा टुप् इत्यस्य अर्थः संक्षिप्तः अर्थः टुप् इत्यस्य संक्षेपः अर्थः टुप् टीका वर्तते मीमांसायाम् टुप्टिका इत्यस्य नामकरणम् एतदर्थं यत् सा टीका संक्षिप्ता वर्तते टुप्टिका टुप् शब्दस्य अर्थः संक्षिप्ता तत् टुप् कथा इदानीं संक्षिप्ता कथा लिख्यते एकपुटात्मिका अथवा अर्धपुटात्मिका कथा यद् लिख्यते तत् टुप् कथा पुटकथा अत्र स्पशकथा अपि लिख्यते स्पशशब्द गुप्तचरार्थे प्रयुक्तः यथा राजनीति रपस्पशा शब्दविद्येव नो भाति राजनीति रपस्पशा अपस्पशा राजनीति न शोभते गुप्तचरं विना राजनीतिः न शोभते तो स्पशशब्द गुप्तचरार्थे प्रयुक्तः तर्हि स्पशकथा जासूसी कहानियां जो जासूसी कहानी हिन्द्यां यदुच्यते सा इदानीं स्पशकथा रूपेण परिचिता वर्तते एवमेव अद्य कान्धारकथा अपि लिख्यते अन्यच्च त्रासदकथा अपि लिख्यते त्रासदकथा टेरर् स्टोरीस् हरर् स्टोरीस् तत्सर्वं लिख्यते किं नास्ति अत्र एतदेव आधुनिकत्वम् एतदेव संस्कृतभाषायाः आधुनिकत्वं प्राचीनत्वं तु वर्तते एव वैदिककालात् प्राचीनरूपं प्रचलति तत् प्राचीनरूपम् अद्यापि प्रचलति अद्य शास्त्रमपि लिख्यते विज्ञानमपि लिख्यते अद्यापि विज्ञानं लिख्यते ऋग्वेदे विज्ञानम् आसीत् अन्येषाम् आचार्याणां साहित्ये उपनिषद् वाङ्मये पौराणिकवाङ्मये सर्वत्र विज्ञानम् आसीत् यथा इदानीं पाढिमहोदयैः उक्तं पतञ्जलिना अत्र न्यूटनस्य गुरुत्वाकर्षणसिद्धान्तः इति सर्वे इदानीं स्वीकुर्वन्ति किन्तु पतञ्जलिः स्व स्थाने अन्तरतमसूत्रे इति तैः यथा उक्तं तत्र गुरुत्वाकर्षणस्य सिद्धान्तः तेन प्रतिपादितः आसीत् नैके आचार्याः विभिन्न विज्ञानविषये स्वमतानि पूर्वमपि उपस्थापितानि आसन् यद् विज्ञानम् इदानीं यदा ऋग्वेदकाले ऋग्वेदसमये सूर्यस्य एकं मया अत्र लिखितं योजनानां सूर्यः निमेषार्धेन योजनानां सहस्रं द्वे शते द्वे च योजने इति गतिः है गतिः सूर्यस्य गतिः निमेषार्धेन कीदृशी वर्तते 2202 योजन और 1,86,000 माइल्स निमेषार्धेन एषा गतिः वर्तते सूर्यस्य इति ऋग्वेदे अस्ति तत्र आधुनिकाः अपि तदेव वदन्ति तत्र भिन्नता न वर्तते शून्यपद्धतिः दशमिलपद्धतिः पूर्वम् अस्माकमेव आचार्यैः प्रदत्तं सङ्कुचत्रयन्त्रं सर्वं गणितीयसिद्धान्तः रसायनशास्त्रसिद्धान्तः तिर्यक्पात्रयन्त्रम् एतत् सर्वं पूर्वमपि आसन् इदानीम् आधुनिकयुगे तदेव नाम तथैव प्रचलति तदेव आधुनिकत्वम् अस्य भाषायाः तत्र पुरन्ध्री अपि जुवति अत एव वदामः संस्कृतभाषा पुरन्ध्री अपि जुवति तत्र सा तत्र साहित्यस्य भाषा अपि भवति शास्त्रस्यापि भाषा भवति एतादृशी भाषा अन्या भाषा प्रायः विश्वे नास्ति यस्यां भाषायां सर्वं भवति एतादृशी भाषा नास्ति इदानीं तद्युगं गतं यदा संस्कृतं केवलं वेदकर्मकाण्डयोः भाषा ज्योतिषादि शास्त्राणां भाषा तथा नास्ति इदानीं संस्कृतम् आधुनिकविज्ञानस्यापि भाषा वर्तते
किं वक्तव्यं सर्वम् अस्माकं पूर्ववक्तृभिः प्रतिपादितमेव भवन्तः अग्रिमे सप्ताहे आगामिनि सप्ताहे केवलं संस्कृते संस्कृतविषये एव चर्चां कुर्वन्तः भविष्यन्ति बहु किमपि ज्ञास्यन्ति यद् ज्ञातं तद् अन्यान् वदिष्यन्ति केवलम् अस्माकं लक्ष्यं संस्कृतसप्ताहस्य लक्ष्यम् एतदेव न भवेत् यत् अयं वयम् अस्मासु एव चर्चां कृत्वा विरमामः तथा उद्देश्यं न भवेत् वस्तुतः वयं तु संस्कृतं जानीमः संस्कृतस्य महत्त्वविषये जानीमः कश्चित् अल्पं जानाति कश्चित् बहु जानाति महत्त्व महत्त्वविषये सर्वे जानन्ति संस्कृतस्य महत्त्वं जानन्ति अत एव छात्राः अत्र संस्कृतं पठितुम् आगच्छन्ति किन्तु अन्ये यथा आगच्छेयुः तदर्थम् अस्माकं यत्नः करणीयः अत एव अस्माकं कुलपतिमहोदयैः अस्मिन् वर्षे एकः पदक्षेपः गृहीतः सर्वेषु परिसरेषु सूचनाः गताः सन्ति यत् अस्माभिः याः प्रतियोगिताः आयोज्यन्ते अस्माकं परिसरेषु अस्माकम् आदर्शमहाविद्यालयेषु तासु काश्चन प्रतियोगिताः वयं बहिर्गत्वा आधुनिकविद्यालयेषु आधुनिकमहाविद्यालयेषु आधुनिकविश्वविद्यालयेषु गत्वा तत्र काश्चन प्रतियोगिताः आयोजयिष्यन्ति तत्र अस्माकं छात्राः अपि गमिष्यन्ति तेषामपि छात्राः तत्र भागं ग्रहिष्यन्ति वयं विज्ञापनं कुर्वन्ति ते आगच्छन्ति बहिष्टाः छात्राः अत्र आगच्छन्ति अस्मिन् वर्षे वयं बहिर्गच्छामः बहिर्गत्वा ते अनुमतिं प्राप्य तेषां महाविद्यालये कार्यक्रमं कुर्मश्चेत् तर्हि तत्र पब्लिक् अवेर्नेस् सामान्यजनेषु चैतन्यं किञ्चित् आगमिष्यति संस्कृतविषये तद्विषये अस्माकं प्रयासः भवेत् मया यदि ये संयोजकाः सन्ति ये इदानीम् अस्मिन् संस्कृतसप्ताहमहोत्सवस्य समितौ ये सदस्याः सन्ति तान् सर्वान् अहं प्रार्थितवान् यत् अस्मिन् वर्षे याः प्रतियोगिताः आयोजयिष्यन्ते तासु कश्चन बहिरेव भवन्तु ते तथा कल्पयिष्यन्ति भवन्तः अस्माकं छात्राः अपि तत्र गमिष्यन्ति एवं बहु किमपि अस्माभिः कल्पितमस्ति यथा सङ्कल्पं किं किं कर्तुं शक्यते तद् भविष्यमेव वदिष्यति कालः एव वदिष्यति किं कर्तुं शक्नुमः इच्छामः बहु किमपि कर्तुं तद् अर्धमपि यदि कुर्मः तर्हि अपि वयं सफलाः इति वक्तुं शक्नुमः अत्र एसि कार्यं न करोति इति प्रायः दृश्यते अतः सर्वे औष्ण्यम् अनुभवन्ति अतः भाषणं दीर्घतरं न भवेत् किञ्चित् भाषणम् अत्रैव किं कृत्वा लघुकृत्य सर्वान् ये अतिथयः अत्र अस्माकम् अनुरोधं स्वीकृत्य आगतवन्तः तान् धन्यवादैः समाजयित्वा भवन्तः सर्वे ये अत्र उपविश्य कार्यक्रमस्य साक्षिणः भवन्ति भवन्तः वस्तुतः आयोजकाः अस्माकम् आचार्याः सर्वे आयोजकाः ते अपि साक्षिणः अस्य कार्यक्रमस्य साक्षिणः छात्राः ये स्वच्छाः अत्र उपविशन्ति अग्रिमेषु कार्यक्रमेषु तादृशी स्थितिः भवेत् यत् छात्राणाम् उपवेष्टुं अत्र स्थानाभावः भवेत् इदानीं केचन एव आसन्दाः रिक्ताः सन्ति बहवः आसन्दाः पूर्णाः सन्ति इति सन्तोषः तथापि अग्रिमेषु कार्यक्रमेषु संस्कृतकार्यक्रमेषु एतादृशी स्थितिः भवेत् यत् यथा आसन्दाः तत्र योजिताः सन्ति प्लास्टिक् आसन्दाः तथैव सर्वत्र आसन्दान् योजयित्वा मध्ये अपि आसन्दान् स्थापयित्वा तथापि छात्राः यदि बहिर्दण्डायमानाः भवन्ति तर्हि अस्माकं महान् सन्तोषः भविष्यति तर्हि सन्तोषः संस्कृतसप्ताहस्य साफल्यं तत्रैव भविष्यति इति विश्वस्य विरमामि विस्तरात् धन्यवादः धन्यवादाः आचार्याः पुनः पुनः उद्घोषः भवति विज्ञापनं भवति पुनरेकवारम् अहमपि विज्ञापयामि
अस्याः भाषायाः सुरक्षा अस्माभिः करणीया, अस्याः संस्कृत मातुः प्रचार प्रसारः अस्माभिः करणीयः वर्तते इति पुनः पुनः विज्ञापयामि। यदि अस्याः भाषायाः पद्यं वस्तुतः मया एकं संस्कृतगौरवशतकम् इति लिखितं। शतकं वर्तते परन्तु तत्र शतकत्रयं वर्तते, त्रिशतात्मकम् एकं काव्यं वर्तते संस्कृतगौरवम् इति। ततः कानिचन पद्यानि श्रावयितुम् इष्टवान् परन्तु विस्मृतवान्। अत एव मया यदा उक्तं यत् तत् श्रावणीयम् आसीत् समन्वयिकाभिः अवसरः प्रदत्तः। पद्यचतुष्टये संस्कृतवाङ्मयस्याः सुमहत्यपरम्पराः, तासां परम्पराणां च प्रभावः संस्कृतौ महान्। विचित्येव पठामि। वेदैः सुसंस्कृता भाषा प्रकृति प्रत्ययादिभिः अन्वर्थनाम लोके स्याः, संस्कृतं संस्कृतं वै प्रसिद्ध्यति। संस्करोत्यत्र भावांश्च, भावांश्च संस्करोति, संस्करोत्य सरी संस्करोत्यत्र, संस्करोत्यत्र भावांश्च शुद्धिं प्रापयति पुनः प्रसिद्ध्यति स्वरूपं च वाक्यविश्लेषणात्मकम्। तत्त्वसमीक्षणेनापि संस्कृतेयं मता क्वचित् संस्कारसंस्कृतिभ्यां तु स्थितिरस्यापि शिष्यति। दैवीभागभिदा चेयं सुरभाषा सुसंस्कृता श्रेष्ठत्वं संस्कृतस्यास्य नामभिर्व्यक्त्यते शोके। नामभिर्व्यक्त्यते इति देवृशब्दः श्रेष्ठार्थैः प्रयुज्यते। देवभाषा इति यदा वदामः श्रेष्ठभाषा इति भवति। भाषा प्राकृतिकी चेयं न मृता न मरिष्यति, मृतान् सञ्जीवयत्येषा सञ्जीवनी परा क्वचित्। एषा भाषा प्राकृतिकी भाषा, सङ्गणकस्य कृते इयं भाषा प्राकृतिकी भाषा वर्तते इति आधुनिकैः इदानीं स्वीकृतं। सङ्गणकस्य कृते यदि काचित् भाषा नेचुरल् लाङ्ग्वेज् भवितुम् अर्हति सा भाषा संस्कृतमेव इति अस्माकं वैज्ञानिकैः स्वीकृतं। भाषा प्राकृतिकी चेयं न मृता न मरिष्यति, मृतान् सञ्जीवयत्येषा। ये अमर क्यों है ना, मृतान् सञ्जीवयत्येषा सञ्जीवनी परा क्वचित्। धन्यवाद। सत्यमाचार्यैः संस्कृतस्य यद् मूलं वर्तते, संस्कृतं किमस्ति, संस्कृतभाषायाः गौरवं चतुर्भिः श्लोकैः अत्र प्रतिपादिताः। मया तदेव तत्त्वं भवतां पुरस्तात् पुनरेकवारं तत्र उपस्थाप्यते। पुनः विज्ञापयामि, संस्कृतम् अस्माभिः संरक्षणीयं वर्तते, संस्कृतस्य प्रचारः करणीयः, संस्कृतस्य प्रसारः करणीयः।